हरिः ॐ विश्वानि देवादेव विश्वानि देवा साविताः सावितर्देव विश्वानि देवा साविताः देवा साविताः सावितर्देवा देवा सावितर्दुरितानि दुरितानि सावितर्देवा देवा सावितर्दुरितानि सावितर्दुरितानि दुरितानि साविताः सावितर्दुरितानि परा परा दुरितानि साविताः सावितर्दुरितानि परा दुरितानि परा परा दुरितानि दुरितानि परा सुवा सुवा परा दुरितानि दुरितानि परा सुवा दुरितानि तिदुहितानि परा सुवा सुवा परा परा सुवा सुवेति सुवा सद्भदरं भदरं जति यद्भदरं तत्तद्भदरं जति यद्भदरं तदा भदरं तत्तद्भदरं भदरं तन्नो नस्तद्भदरं भदरं तन्नः तन्नो नस्तत्तन्न आसुवा सुवा नस्तत्तन्न आसुवा न आसुवा सुवा नो न आसुवा आसुवा सुवेति सुवा हरिः